इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य अवदत् यत् तस्य प्रशासनस्य प्रतिबद्धतायाः समर्पणस्य परिश्रमस्य च कारणात् 25 कोटिशः जनाः दरिद्रात् मुक्ताः जाताः। केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः आश्वासितवान् यत् प्रशासनं कृषिक्षेत्रे अनियमिततां न स्वीकरिष्यति इति। श्वः आयोक्ष्यमाणे 70 सदस्यात्मिकायाः दिल्ली विधानसभायाः निर्वाचनं सुचारुरूपेण सम्पादयितुं सर्वाः सज्जताः पूरिताः सन्ति। अपि च चीनदेशः अमेरिकादेशस्य उत्पादेषु प्रतिकारशुल्कम् आरोपयिष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य अवदत् यत् तस्य प्रशासनेन निर्धनानां कल्याणार्थं नैके पदक्षेपाः उत्थापिताः, यस्य परिणामेन 25 कोटिशः जनाः दारिद्र्यात् मुक्ताः जाताः। असौ अवदत् यत् अस्य प्रशासनस्य प्रतिबद्धतायाः समर्पणस्य परिश्रमस्य च कारणात् एतत् शक्यम् अभवत्। सः एतदपि अकथयत् यत् प्रशासनं वित्तीय विवेकम् अनुसरन् विकासाय कार्यं कुर्वन् अस्ति। प्रधानमन्त्री अद्य लोकसभायां राष्ट्रपतेः अभिभाषणस्य धन्यवाद प्रस्तावस्य चर्चायाः प्रत्युत्तरे उक्तवान्। राष्ट्रपतेः अभिभाषणस्य प्रशंसां कुर्वन् प्रधानमन्त्री अवदत् यत् एतत् प्रेरकम् आसीत्, तथा च विकसित भारताय प्रशासनस्य प्रयत्नान् अपि शक्तिम् अददात्। राष्ट्रपति जी के संबोधन में अगर हम बारीकी इसको अध्ययन करेंगे तो ये साफ नजर आता है कि उन्होंने देश के सामने भविष्य के 25 वर्ष और विकसित भारत के लिए एक नया विश्वास जगाने वाली बात, एक प्रकार से आदरणीय राष्ट्रपति जी का ये उद्बोधन विकसित भारत के संकल्प को मजबूती देने वाला है, नया विश्वास पैदा करने वाला है और जन सामान्य को प्रेरित करने वाला है। प्रशासनेन कृताः उपक्रमाः प्रकाश्य प्रधानमन्त्री अवदत् यत् सम्पूर्णे देशे निर्धनजनेभ्यः 4 कोटि गृहाणि प्रदत्तानि, अथ 12 कोटि शौचालयाः च निर्मिताः, येन कोटिशः जनानां विशेषरूपेण महिलानां जीवनं सरलं जातम्। अद्य केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः आश्वासितवान् यत् प्रशासनं कृषिक्षेत्रे अनियमिततां न स्वीकरिष्यति इति। भ्रष्टाचारविरुद्धम् उचितकार्याचरणम् अपि भविष्यति। अद्य लोकसभायां प्रश्नकाले तेन इदमुक्तम्। महाराष्ट्रस्य कृषिविभागे 5 सहस्र कोटि रूप्यकाणां भ्रष्टाचारस्य आरोपानाम् उत्तरं प्रददन् मन्त्री एनसीपी नेतुः सुप्रिया सुले इत्यस्याः उत्तरं ददति स्म। श्री चौहानः अवदत् यत् यदि किमपि अनियमितं दृश्यते तर्हि अन्वेषणं भविष्यति, दोषिणः विरुद्धम् उचितकार्याचरणं च भविष्यति। मैं आपके माध्यम से देश के किसानों को ये बताना चाहता हूँ कि अगर कहीं गड़बड़ हुई और वो प्रमाणित हुई तो गड़बड़ करने वाले को कभी छोड़ा नहीं जाएगा। ये हमारी प्रतिबद्धता है। महाराष्ट्र सरकार ने भी फसल बीमा योजना के क्रियान्वयन में सुधारात्मक कदम भी उठाए हैं और महाराष्ट्र में 80-110 का मॉडल लागू किया गया है। मैं फिर आश्वस्त करता हूँ कि अगर कहीं गड़बड़ है तो जांच होगी और प्रमाणित हो गई तो गड़बड़ करने वाले को छोड़ा नहीं जाएगा। कृषिमन्त्री कृषकाणाम् आयवर्धनाय प्रधानमन्त्रिणः नरेन्द्र मोदिनः प्रतिबद्धतायां बलं दत्तवान्। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सम्प्रति महाकुंभ वार्ताः श्रूयन्ताम्। देश-विदेशयोः प्रमुखाः जनाः गंगा यमुना सरस्वती नदीनां पवित्र त्रिवेणी संगमे आस्थापूर्णं स्नानं कुर्वन्ति। भूटानदेशस्य
नरेशः जिग्मे खेसर नामग्याल वांगचुक इत्येषः अद्य प्रातः प्रयागराजं सम्प्राप्य मुख्यमन्त्रिणा योगी आदित्यनाथेन सह त्रिवेणी संगमे पूजार्चनां कृतवान्। भूटान नरेशः ह्यः उत्तरप्रदेशे लखनऊ नगरं सम्प्राप्तवान्। भूटानदेशस्य राजा प्रयागराजे अक्षयवटं बृहद् हनुमान मन्दिरं च प्रति दर्शनार्थं गतवान्। अत्रावसरे उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अपि उपस्थितः आसीत्। भूटानदेशस्य राज्ञः एषा यात्रा भारत भूटानदेशयोः मैत्री सांस्कृतिक सम्बन्धान् च अधिकं सुदृढं कर्तुं महत्वपूर्णा वर्तते। मेलकस्य आरम्भः जनवरी मासस्य 13 दिनाङ्के अभवत्। अद्यावधि 38 कोट्यधिकाः श्रद्धालवः त्रिवेणी संगमे स्नानम् अकुर्वन्। तत्रैव महाकुम्भ प्रयागराजे वसन्तपञ्चम्याः दिव्यं भव्यं च अमृतस्नानं समाप्तम्, यत्र प्रयागराजस्य त्रिवेणी संगमे देश विदेशात् सहस्रशः श्रद्धालवः पवित्रं स्नानम् अकुर्वन्। मेलक प्राधिकरणेन अनुमानितं यत् वसन्तपञ्चमी पर्वणि प्रायः 5.2 कोट्यधिकाः श्रद्धालवः संगम स्नानम् अकुर्वन्। अमृतस्नाने भागं ग्रहीतुं गतेभ्यः दिनेभ्यः लक्षोपलक्षाः श्रद्धालवः प्रयागराजं सम्प्राप्तवान्। अवधेयास्पदं वर्तते यत् प्रयागराज रेलमण्डलेन तीर्थयात्रिणां सुगम आवागमनार्थं वसन्तपञ्चमी पर्वणः दिवसे 6,100 मेलक विशेष रेलयानानि सफलतया प्रचालितानि। संस्कृतवार्ता कक्षतः ऋचा झा। श्वः आयोक्ष्यमाणे 70 सदस्यात्मिकायाः दिल्ली विधानसभायाः निर्वाचनं सुचारुरूपेण सम्पादयितुं सर्वाः सज्जताः पूरिताः सन्ति। मतदानं प्रातः 7:00 सायं 6:00 यावत् प्रचलिष्यति। 55 लक्षाधिकैक कोटितोऽप्यधिक मतदातारः स्वमताधिकाराणां प्रयोगं करिष्यन्ति। दिल्ली विधानसभायां भाजपा आम आदमी पार्टी कांग्रेस इत्येतेषु मध्ये त्रिपक्षीय स्पर्धा दृश्यते। विधानसभा निर्वाचने 99,600 यावत् प्रत्याशिनः नैर्वाचनिक समराङ्गणे सन्ति। मतगणना शनिवासरे 8 दिनाङ्के भविष्यति। निर्वाचनायोगेन विधानसभा निर्वाचनार्थं 80,000 लक्षं यावत् कर्मचारिणः नियोजिताः सन्ति। मतदातॄन् आक्रष्टुं प्रलोभनेषु 20,200 कोटिरूप्यकाणि, मद्यं, मादकद्रव्याणि, उपहाराणि च गृहीतानि। संसदीय कार्याणां मन्त्री किरेन रिजिजुः एकस्मिन् सामाजिकान्तर्जालीय सन्देशे विपक्षस्य नेतुः कांग्रेस नेतुः च राहुल गान्धिनः वाक्प्रहारे उक्तवान् यत् सः अनुसूचित जाति, अनुसूचित जनजाति, अन्यपश्चवर्ति वर्ग इत्येतेषु विषयेषु चर्चां कुर्वन् अस्ति। परञ्च अन्यपश्चवर्ति वर्ग समुदायस्य बृहत्तमं नेतृत्वं प्रधानमन्त्रिणं मोदिनं ज्ञातुम् असफलः जातः। राहुल गांधी जी पिछले 2-3 सालों में हर समय ओबीसी, एसटी, एससी, ओबीसी ये बात करते रहते हैं। देश का सबसे बड़ा ओबीसी का चेहरा खुद प्रधानमंत्री है। हम खुद भी एसटी है। आज संसदीय कार्य मंत्री के रूप में काम कर रहा हूँ। हमारे जो राज्य मंत्री अर्जुन राम मेघवाल जी जो कानून मंत्री के रूप में भी काम कर रहे हैं, वो शेड्यूल कास्ट है। अद्य अमेरिका देशस्य राष्ट्रपतिना डोनाल्ड ट्रम्प इत्यनेन चीन देशस्य वस्तुषु आरोपितस्य 10% मितस्य शुल्कस्य प्रतिक्रियारूपेण चीनदेशः प्रतीकारोपान् अघोषयत्। चीनदेशस्य वाणिज्य मन्त्रालयः अवदत् यत् सः अमेरिकादेशस्य उत्पादेषु प्रतिकारशुल्कम् आरोपयिष्यति। प्रतिकारोपायेषु अमेरिकादेशात् अंगारस्य, द्रवीकृत प्राकृतवातेः च आयातेषु 15% यावत् करः सम्मिलितो वर्तते। अशोधित तैलेषु, कृषियन्त्रेषु, बृहत् यन्त्र कारयानेषु च 10% मितं शुल्कं भविष्यति। भारतेन अस्मै वर्षाय संयुक्त राष्ट्रसंघस्य नियमित वित्त संकल्पनापत्रे कृते महत्वपूर्णं योगदानं प्रदत्तम्, यस्य व्ययः आहत्य 4.37 मिलियन अमेरिकीय डॉलर मितः अस्ति इति वार्ताः।